उदासीनो भव्यजः सर्वारम्भ परित्यागी यो मद्भक्तः समेति न शोचति न काङ्क्षति शुभाशुभः परित्यागी भवति मात्रौ च मित्रे च अदामानावमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्य ते मौनी सन्तुष्टो येन केनचिद् अनिकेतस्य मतिः भवति मामेति यो नरः धन्यामृतमिदम् यदोक्तम् पर्युपासते सिद्धगानामत्परमा भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः।